अथ श्रीमद्भागवत महापुराणं स्कन्दं 3 अध्यायं 20 श्लोकास् 1 to 20। अथ विंशोऽध्यायः। शौनक उवाच महीं प्रतिष्ठामध्यस्य सौते स्वायम्भुवो मनुः कान्यन्वतिष्ठद्वाराणि मार्गायावरजन्मनां क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सापत्यम् अघवान् इति द्वैपायनादनवरो महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमं तयोः संवदतोः सूत प्रवृत्ता ह्यमलाः कथाः आपो गाङ्गा इवाघग्निः हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रन्ते कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् एवम् उग्रश्रवाः पृष्ट ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मः तानाह श्रूयताम् इति। सूत उवाच हरेर्धृतक्रोडतनो स्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हतं सञ्जातहर्षो मुनिमाहभारतः। विदुर उवाच प्रजापतिपतिः सृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रबृह्य व्यक्तमार्गवित् ये मारीच्यादयो विप्रा यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् कथं ये तद् अभावयन् सद्वितीयाः किमसृजन् स्वतन्त्रा उत कर्मसु आहोस्वित् संहताः सर्वे इदं स्म समकल्पयन्। मैत्रेय उवाच दैवेन दुर्वितर्क्येण परेण निमिषेण च जातक्षो भाद्भगवतो महानासीद् गुणत्रयात् रजः प्रधानान् महतः त्रिलिङ्गो दैवचोदितात् जातः ससर्ज भूतादिः वियदादीनि पञ्चशः तानि चैकैकशस्रष्टुम् असमर्थानि भौतिकं संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसाहस्रम् अन्ववात्सीत्तमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीधिति सर्वजीवनिकायौको यत्र स्वयम् अभूत्स्वराट् सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया ससर्ज छायया विद्यां पञ्चपर्वाणमग्रतः तामिस्रमन्धतामिस्रं तमो मोहो महातमः विससर्जात्मनः कायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रुट्समुद्भवां क्षुत्रुड्भ्याम् उपसृष्टास्ते तं जग्धुम् अभिदुद्रुवुः मा रक्षतैनं जक्षध्वम् इत्यूचुः क्षुत्रुडर्दिताः।
अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 20 श्लोकास् 21 to 40। देवस्तानाः संविघ्नो मां जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजा यूयं बभूविथ देवताः प्रभयायाय दिव्यन् प्रमुखतो सृजत् ते अहार्षुर्देवयन्तो विसृष्टां तां प्रभामहः देवो देवान् जघनतः सृजति स्मातिलोलुपान् त एनं लोलुपतया मैथुनायाभिपेदिरे ततो हसन्स भगवान् असुरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् स उपव्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनम् पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः तायिमा यभितुं पापा उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेकः क्लेशदस्तेषाम् अनासन्नपदां तव सोऽवधार्यास्य कार्पण्यं विविक्ताध्यात्मदर्शनः विमुञ्चात्मतनुं घोराम् इत्युक्तो विमुमोचः तां क्वणच्चरणाम्भोजां मदविह्वललोचनां काञ्चीकलापविलसत् दुकूलच्छन्नरोधसम् अन्योन्यश्लेषयोत्तुङ्ग निरन्तरपयोधरां सुनासां सुद्विजां स्निग्धा हासलीलावलोकनाम् ऊहन्तीं व्रीडयात्मानं नीलालकवरूथिनीम् उपलभ्यासुराधर्मा सर्वे सम्मुमुहुस्त्रियम् अहो रूपमहो धैर्यम् अहो अस्यानवं वयः मध्ये कामयमानानाम् अकामेव विसर्पति वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विस्रम्भात् पर्यपृच्छन् कुमेधसः कासिकस्यासि रम्भोरु को वार्तस्तेऽत्र भामिनी रूपद्रविणपण्येन दुर्भगान्नो विबाधसे या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव उत्सुनोषीक्षमाणानां कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मं घ्नन्त्या मुहुः करतलेन पतत्पतङ्गं मध्यं विषीदति बृहत् स्तनभारभीतं शान्तेव दृष्टिरमला सुशिखासमूहः इति सायन्तनीं सन्ध्याम् असुराः प्रमदायतीं प्रलोभयन्तीं जगृहुः मत्वा मूढधियस्त्रियं प्रहस्य भावगम्भीरं जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां गणान् विससर्ज तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां त एव चाददुः प्रीत्या विश्वावसुपुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्द्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 20 श्लोकास् 41 to
53. जगृहुस्तद्विसृष्टां तां जृम्भाणाख्यां तनुं प्रभोः निद्रामिन्द्रियविक्लेदो यया भूतेषु दृश्यते येनोच्छिष्टान् दर्शयन्ति तमुन्मादं प्रचक्षते ऊर्जस्वन्तं मन्यमाना आत्मानं भगवान् अजः साध्यान् गणान् पितृगणान् परोक्षेणासृजत् प्रभुः त आत्मसर्गं तं कायं पितरः प्रतिपेदिरे साध्येभ्यश्च पितुर्भ्यश्च कवयो यद्वितन्वते सिद्धान् विद्याधरांश्चैव तिरोधानेन सोऽसृजत् तेभ्यो ददात्तम् आत्मानम् अन्तर्धानाख्यमद्भुतम् स किन्नरान् किं पुरुषान् प्रत्यात्म्येनासृजत् प्रभुः मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपं त्यक्तं यत्परमेष्ठिना मिथुनीभूय गायन्तः तमेवोषसि कर्मभिः देहेन वै भोगवता शयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् उत्ससर्जः तद्वपुः ये हीयन्तामुतः केशा अहयस्तेऽङ्गजज्ञिरे सर्पाः प्रसर्पतः क्रूरा नागा भोगोरुकन्धराः स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनोन् ससर्जान्ते मनसा लोकभावनान् तेभ्यस्योत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशशंसुः प्रजापतिम् अहो ये तज्जगत्स्रष्टः सुकृतं बत ते कृतं प्रतिष्ठिताः क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषीन् ऋषिर्हृषीकेशः ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशस्वस्य देहस्यांशमदादजः यत्तत्समाधियोगर्धि तपोविद्याविरक्तिमत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।